शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तभकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रा सत्राणस्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधदते मधुक्षीरद्राक्षा मधुरिमधुरीणाः पणितयः शिवशक्तिः कामः क्षितिरतरविशीतकिरणः स्मरोहंशशक्रस्तदनु च परामारहरयः अमीहृल्लेखाभिस्त्रिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम्।